यस्वद्गिरदव्रक्ताच्छा पारुषच्छा परसतं विघ्नं निघ्नं सततं विक्षक्सेनं तमाश्रये व्यासम् वसिष्ठनप्तारां सिक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुकृतां तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्यै विष्णवे प्रभविष्णवे ओम नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायनवाचा श्रुत्वा धर्मनशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरवाच किमेकं दैवतं लोके किं वापेक्यं परायणं स्तवन्तः कमर्चन्तः प्राप्नुयुर्वाणवा शुभम् को धर्मधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुजन्म संसारबन्धनात् श्रीभीष्मवाच जगत्प्रभं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चया नित्यं भक्ता पुरुषमव्ययं ध्यायन् नमस्यन् च यजमानस्तमेव च अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुरस्तुवन्नित्यं सर्वदुःखातिको भवे ब्रह्मण्यं सर्वधर्मघ्नं लोकानां कीर्तिवर्धनं लोकनाथं महाद्भुतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मधिको मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेनच्छर सदा परमं यो महातेजः परमं यो महातपः परमं यो महाब्रह्मा परमज्ञः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो ह्ययपिता यतः सर्वाणि भूतानि भवत्यादिवागमे यस्मिन् च प्रलयं यान्ति पुनरेव विवक्ष्ये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिन्नाम्न सहस्रस्य वेदव्यासो महामुनिः चन्दोनुष्टप् तथा देवो भगवान् देवकीसुताः अमृतं सोद्भवबीजं शक्तिर्देवकीनन्दनः तिसामा हृदयम् अन्तर्थे विनिच्यते विष्णुं जिष्णुं महाविष्णुं प्रभुविष्णुं महेश्वरम् अनेकरूपदैत्यान्तां नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतां सोद्भवभानुरुतिबीजम् ऋषयपितरो देवा महाभूतानि धातवः जिङ्गमाजिङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साख्यं विद्याशिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत्सर्वं जनार्दनात् एको विष्णुमहाभूतं पृथग्भूत्यनन्यकेशः त्रिलोकान् व्याप्य भूतात्मा बुद्ध्यै विश्वविद्भुवेः इमं समं भगवतो विष्णुव्यासेन कीर्तितं पठिते इच्छत् पुरुषः श्रेयं प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं नमः इति अर्जुनमुवाच पद्मपत्रविशालाक्षा पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्रातभवजनार्दना श्रीभगवानुवाच यो मम नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोमकेन श्लोकेन सुत एव न संशयः ओं नमः इति व्यासवाच वासनाद्यासुदेवस्य वासितन्ते भुवनत्रयं सर्वभूतनिवासोऽपि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ओं नमः इति पार्वतीवाच केनोपायेन लघुना विष्णुनाम सहस्रकं पठिते पंडिते नित्यं श्रोतुमिच्छाम्यहम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे
सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्री सहस्रकोटियुगधारिणे नमः इति। संजय उवाच यत्र योगीश्वरः कृष्ण यत्र पार्थो धनुर्धरः तत्र श्रीर्जयो भूति ध्रुवानीतिर्मतिर्मम। श्रीभगवानुवाच अनन्या चिन्तयो मां यो जनः पर्यपासते तेषां नित्यभियुक्तानां योगक्षेमममाव्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय भवामि युगे युगे। आर्ताविषण्णा शिथिला घोरेषु जुवाषु वर्तमानाः संकीर्तनारायण सप्तमात्रम्। विमुक्ता दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा भूतात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणे च समर्पयामि श्रीनारायणे च समर्पयामि। ॐ नमो नारायणाय।